गलच्छलप्रवाहपावितस्थले करेऽवलम्ब्य लम्बितां भुजङ्गतुङ्गमालिकां टमट्टमट्टमट्टमन्निनादवट्टमर्मयं चकार चण्डताण्डवं तनोतु न शिव शिवम्। चटाकटाः सम्भ्रम भ्रमण्णिलिम्ब निर्झरी विलोल वीचि वल्लरी विराजमान मूर्धनि तगत्तगत्तगच्चलल्ललाटपट्ट पावके किशोर चन्द्रशेखरे रति प्रतिक्षणं मम। तराधरेन्द्र नन्दिनी विलास बन्धु बन्धुर स्फुरद्दिगन्ध्र सन्दति प्रमोदमान मानसे कृपा कटाक्ष धोरणि निरुद्ध दुर्धरापदि क्वचित्तिकम्बरे मनो विनोद मे तु वस्तुनि। षडाभुजङ्ग पिङ्गल स्फुरत्फणामणि प्रभा खडम्ब कुङ्कुमद्रव प्रलिप्त दिग्वदो मुखे मदान्ध सिन्दुर स्फुरत्वगुत्तरीय मेदुरे मनो विनोदमद्भुतं बिभर्तु भूत भर्तरी। ॐ नमः शिवाय। सदाशिवं भजाम्यहं सदाशिवं भजाम्यहं। ॐ नमः शिवाय। सहस्रलोचन प्रभुत्य शेषलेख शेखर प्रसून धोलि धोरणि विदूसराङ्घ्रि बीडपु भुजङ्गराजमालयानि बद्धजाड जूटक श्री ऐचिराय जायतां चकोर बन्धुशेखरः। ललाट चत्वर ज्वलद्धनं जयस्फुलिङ्गपाणि पीत पञ्चसायकां नमन्निलिम्बनायकां सुधामयूकलेखया विराजमान शेखरं महाकपालि सम्पते शिरोजटालमस्तु नः। कराल बालपट्टिका तगत्तगत्तगज्ज्वलद्धनं जयाहुति कृत प्रचण्ड पञ्चसायके तराधरेन्द्र नन्दिनी कुचाग्र चित्रपत्रक प्रकल्पनैक शिल्पिनी त्रिलोचनैरतिर्मम। नवीनमेघमण्डले निरुद्ध दुर्धर स्फुरः कहूनिषीदिनीतमप्रबन्ध बन्ध कन्तरः निलिम्ब निर्चरीधरस्तु नोतु कृत्य सिन्तुरः कलानिधान बन्धुरः श्रियं जगत्तुरन्धरः। ॐ प्रफुल्लनील पङ्कज प्रपञ्चकालिम प्रभावलम्बिकन्त कन्तलि रुचिप्रबन्धकन्तरं स्मरच्छिदं पुरच्छिदं भवच्छिदं मगच्छिदं गजच्छिदान्तगच्छिदं तमन्तगच्छिदं भजे। अकर्व सर्वमङ्गला कला कदम्ब मञ्जरी रसप्रवाह माधुरी विजृम्भणा मधुवृतं स्वरान्तकं पुरान्तकं भवान्तकं मकान्तकं गजान्तकान्तकान्तकं तमन्तकान्तकं भजे। ॐ जयद्वदव्रविभ्रम भ्रमद्भुजङ्गमश्वस्तुत्मिरीगमक्रमस्फुरत्करालबालहव्यवातिमित्तिमित्तिमित्वनं मृदङ्गतुङ्गमङ्गलध्वनिक्रम प्रवर्तित प्रचण्डताण्डव शिवा। दृशद्विचित्रतल्पयोर्भुजङ्गमौक्तिकस्रजो गरिष्ठरत्नलोष्टयो शिरुद्विपक्षपक्षयो त्रिशारविन्दचक्षुषो प्रजामही महेन्द्रयो समप्रवर्तिका कदा सदाशिवं भजाम्यहम्। ॐ नमः शिवाय। ॐ नमः शिवाय।